नारायण द्वादशादित्या रुद्र बसवः सर्वाणि च छन्दागुंसे देव समुत्पद्यन्ते नारायण प्रवर्तन्ते नारायणे प्रणीयन्ते एतद्ऋग्वेदशिरो योधीते ॐ अधनित्यो नारायणः ब्रह्मा नारायणः शिवश्च नारायणः शक्रश्च नारायणः कालश्च नारायणः दिशश्च नारायणः विदिशश्च नारायणः ऊर्ध्वश्च नारायणः अधश्च नारायणः अन्तर्बहिश्च नारायणः नारायण एवेदगो सर्वं यद्भूतं यच्च भव्यं निष्कलङ्को निरञ्जनो निर्मलो निराख्यातशुद्धो देव एको नारायणः तद्वितीयोऽस्ति कश्चित् एवं वेद स विष्णुरेव भवति स विष्णुरेव भवति एतद्यजुर्वेदशिरो योधीते ओमित्यग्रे व्याहरेत् मम इति पश्चात् नारायणायेत्युपरिष्टात् ओमित्येकाक्षरं लम इति द्वे अक्षरे नारायणायेति पञ्चाक्षराणि एतद्वै नारायणस्याष्टाक्षरं पदम् यो ह वै नारायणस्याष्टाक्षरं पदमध्येति अनपब्रुवः सर्वमायुः